ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्न पाण्ड्यकण्ठादिराजग त्वद्भक्तात्मा चन्द्रनाद्रौ कदाचित् त्वत्सेवायामग्नधीरालुलोके नैवागस्त्यं प्राप्तमादित्यकामम्। कुम्भोद्भूति सम्भृत क्रोधबारः स्तब्धात्मा त्वम् अस्ति भूयं भजेति। शक्त्वाथैनं प्रत्यगात्सोऽपि लेभि अस्तीन्द्रद्वन्द्वस्मृत्यु व्यक्तिधन्यम् दुक्ताम्बोधे मध्यभाजी त्रिकूटे क्रीडन् शैले यूथपोयो वशाभिः सर्वान् जन्धूनत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभग। स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं केथान प्रजानन् कदाचित् शैलप्रान्ते धर्मतान्तः सरस्यां यूतैः साधन् त्वत्प्रणुन्नोभिरेमे ऊगुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तितोऽसि त्वकानाम्। त्वत्सेवायां वैभवा दुर्निरोधं युध्यन्तन्तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदे काव्यसिद्ध्यै नक्राक्रान्तम् अस्ति वर्यं व्यतास्त्वम् आर्त्युव्यक्तप्राक्तन ज्ञानभक्तिः शुण्डोषितैः पुण्डरीकैः समर्चन् विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं योऽन्वगादित् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यै नागमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्ष्यात्रूढः प्रेक्षितो भूस्पुरस्तात् अस्तीन्द्रन्तम् अस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य देदीप्यते स्म। एतत् वृद्धं त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् युत्युक्त्वैनं तेन सार्धं गदस्वं तिष्ण्यौ विष्णोपागिवातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम्। दुर्वासासुरवनितात्त दिव्यमाल्यं शक्राय स्वयमुपदाय च तत्र भूयः नागेन्द्र प्रतिमृदिदेशशापचक्रं काक्षान्तिस्त्वदितर देवतांशजानां शापेन शापेन प्रतितजरेत निर्जरेन्द्रे देवेष्वप्यसुर जितेषु निष्प्रपेषु सर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाण प्रभव समं भवन्तमापुः ब्रह्माद्यै सुतमहिमा चिरन् तदानीं प्रादुष्यन् वरद पुरः परेण धाम्ना हे देवादितिकुल
दितिजकुलैर्विधाय सन्धिं पीयूषं परिमततेति पर्यशास्त्वं सन्धानं कृतवती दानवैसुरौघे मन्थानं नयति मदेन मन्तराद्रिं पृष्टेऽस्मिन् पदरमिवोद्वहन् गहेन्द्रे सत्यस्त्वं विनिहितवान् पयः पयोदौ आधाय धृतमतवासिकुवरत्रां पादोत्थौ विनिहित सर्वबीजजाले प्राब्धे मदनविधौ सुरासुरैस्तैः व्याजात्वं भुजमुखे करो सुरा व्याजात्वं भुजगमुखे करो सुरारिन् शुक्ताद्रौ शुभितजलोदरे तदानीं दुग्धार्थौ गुरुतर भारतो निमग्ने देवेषु विदिततमेषु तत्प्रियैषी प्राणैषि कमठतनुं कठोरपृष्ठां वज्रातिस्थिरतर कर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधे गुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधर नाथमुन्निनेत उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथु दृढमिह सम्मदेन सर्वे आविश्य द्वितीय गणेऽपि सर्पराजे वैवस्यं परिशमयन्नविन्वृतस्थान् उद्दामभ्रमणजौ नमद्गिरीन्द्रन्यस्थैकस्थिरतर अस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्तानुनुरुपातपुष्पवर्षाः दैत्यौघे भुजगमुखा निलेन तत्ते तेनैव त्रिदशकुले विकिञ्चितार्थे कारुण्यात् तव किल देववारिवागाः प्रावर्षन्नमरगणान्न दैत्यसङ्गान् उद्भ्राम्यत् भगुतिमि नक्रचक्रवाले तत्राब्धौ चिरमति तेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पागिरोगात् इति श्रीमन्नारायणीये क्षीराब्धिमतने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तं। नारायणाखिल गुरु भगवन् नमस्ते। नारायणाखिल गुरु भगवन् नमस्ते। अथ अष्टाविंशतितमं दशकम् अमृतमथने कालकूटात् उत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च गरलन्तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमतस्तु सुरासुरेषु जाता सुरभिस्ता ऋषिशून्यतास्त्रिधामन् हयरत्नमभूतते भरत्नम् द्युतरुश्चाप्सरसः सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलोऽपि स्पृगया बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिका व्यदारीत् सकलोपकृतापि शेषनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यसिञ्चन् अभिषेकजलानुपादिमुक्तत्वदुपाङ्गैरविभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्तामराधयोन् वभूषन् वरणस्रजमातभृङ्गनादां ददति चाकुचकुम्भमन्तयानां पदसिञ्चित मञ्जुनूपुरा त्वां
कलितो व्रीलविलासमाससाद गिरिशद्रिगिनादि सर्वदेवान् गिरिशद्रिगिनादि सर्वदेवान् गुणभाजोऽप्य विमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये गिरिशस्त्रिहिनादि सर्वदेवान् गुणभाजोऽप्य विमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निगिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानि धैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्षण श्री परिवृष्ट्या परिपुष्टमाश विश्वम् अधिमोगन विभ्रमा तदानीं मतयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेना अतिसम्माननया मगासुरेभ्यः तरुणाम्बुत सुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन्कराभ्याम् अखिलार्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटोत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ एकोनत्रिंशत्तमं दशकं देवानाममृतोपलब्धि प्रकारवर्णनम् उद्गच्छतस्तव करामृत हरत्सु दैत्येषु दानशरणाननुनीय देवान् सद्यस्तिरोधित देव भवत्प्रभावात् उद्यस्त्वयूत्य कलहादिदिजा बभूवुः श्यामां रुचापि व्यसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलकं परिमुच्य सर्वी तृष्णाकुला प्रतिययुस्त्वद्रोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामि मामित्यारूढरागविवशानभिया च तोमुन् विश्वस्यते मयि गतं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानि मोदा सुधा कलशमेषु तदत्सु सात्वं दुश्चेष्टितं मम सहत्यमिति ब्रुवाणा पङ्क्तिप्रभेद विनिवेशित देवदैत्याः लीलाविलासगतिभिः समता सुधान्ताम् अस्माभ्यं प्रणयिनीत्य सुरेषु तेषु जोषं सिते स्वथ समाप्य वदां सुरेषु त्वं भक्तलोकवसगो निजरूपमेत्य स्वर्भानुमर्थ परिपीत सुदौव्यलावीः त्वत्तः सुदाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरः खलु देव्य गृह्णन् घोरेथमुच्यति रणे बलिदैत्यमाया व्योमोहिते सुरगणे त्वमिहा विरासीः त्वं कालनेमिमथ मालिमुखाञ्जगन्त शक्रो जगान बलिजम्भवलान् सपाकान् शुष्कार्धतुष्करवदे नमुचौ चलूने
फेनेन नारद गिरान्यरुणोरनन् त्वां योषा वभूतनुजमोहन माहितन्ते श्रुत्वा विलोकन कुतूहलवान् महेशः भूतैः समं गिरिजया जगतः पदन्ते स्तुत्वा ब्रवीत्तपि मतन्तमतोदिरोधाः आरामसी मणिच कन्तुक गातलीला लोलायमाननयताङ्कमणिं मनोज्ञां त्वामेष वीक्ष्य विगलत्वसना मनोभूवेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विधृतवती मुपताव्य देवः वीर्यप्रमोक्ष विकसत् परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववाद निकेतनाथ इति श्रीमन्नारायणीये देवामृतोपलब्धि प्रकार वर्णनं नाम 39तमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ 30तमं दशकं वामनावतार वर्णनं शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुं कृतिवर्धितोष्मा विक्रान्तिमान् भयनिलीन सुरान् त्रिलोकीं चक्रे वशीस तव चक्रमुखादभीतः पुत्रातिदर्शनवशादतिथिर्विषण्णा तङ्काश्यपन्निजपतिं शरणं प्रपन्ना तत्पूजनं तदुदितं हि पयोवृताख्यं सा द्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्च तामिग भवत्तनयो भवेयं गोप्यम् अतीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निध तत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुनो विधात्री त्वं काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूद च प्रकट वैष्णव दिव्य रूपं स्वाद्वादशी श्रवण पुण्यदिने भवन्तं पुण्याश्रमन्तमपि वर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पृथुभ्यां त्वन्तक्षणे पठुतमो वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्जी दण्डाजिनाक्षवलयादिभिरच्य मानः ते दीप्यमानवपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकुता स्वमेधं गात्रेण भावि महिमोजित गौरवं प्राक् व्यावृण्वतेव तरणिं चलयन्नयासीः छत्रं परोष्मतिरनार्थमिवा ददानः दण्डं च दानवजनेष्विव सन्निधातुं तान्नर्मतोत्तरतटे हयमेधसा शालाम् आसेतुषि त्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दगनोन् सनत्कुमारः योगीन कोयमिति शुक्रमुखैः सशङ्के आनीतमाशु भृगुभिर्मघसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणीत्य पादौ तत्तोयमन्वधृतमूर्धनि तीर्थतीर्थं प्रह्लाद वंशजतया क्रतुभिर्द्विजेषु विश्वासतो नुतदितं दितिजोऽपि लेभ्ये यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं
सत्वं विभो गुरुपुरालय पालयेताः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम 30तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते, नारायणाखिल गुरो भगवन् नमस्ते। अत 31तमं दशकं बलिदर्पहरणवर्णनम्। प्रीत्या दैत्यस्तव तनुमग प्रेक्षणा सर्वथापि त्वामाराध्यन्नचितर रचयन्नञ्जलिं सञ्जगात मत्तः किन्ते समभिलषितौ विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनि वापि सर्वं प्रदास्ये तामक्षीणा बलिगिरमुपाकर्ण्य कारुण्यपूर्णो यस्योत्सेकं समयितुमनः दैत्यवंशं प्रशंसन् भूमिं पादत्रय परिमितां प्रार्थयामासि तत्त्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिग कीयाचसे भालिसस्त्वं सर्वां भूमि वृणु किं मुने यालपत्वां सदृप्यन् यस्मादर्पा त्रिपद परिपूर्ति यक्ष्मः क्षेमवातान् बन्धन् सासा वगमत ततर्कोऽपि गाढोपशान्त्यै पादत्रय्यायधिनमुदितो विष्टपैर्नापि तुष्येत् युत्युक्तेऽस्मिन् वरद भवते दातु कामे ततोऽयं दैत्याचार्यस्तव खलु परीक्षार्थिन प्रेतनार्थं मामादेयं हरिरयमिति व्यक्तमेवापभाषे याचत्येवै यदि च भगवान् पूर्णकामोऽस्मि सोऽहं तास्याम् एव स्थिरमिति वदन् काश्यसक्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया तत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रापयत्तोय पूर्वं निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाणे मुमुचुर्षय सामरा पुष्पवर्षं दिव्यं रूपं तव च दतितं पश्यता विश्वभाजाम् उच्चैरुच्चैरवितदवतीकृत्य विश्वाण्डभाण्डं त्वत्पादाग्रं निजपदगदं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसि च पुनात् यज्जलौ विश्वलोकान् सर्वे हर्षोत्कर्षात् सुबहुननृते केचरैरुत्सवेऽस्मिन् भेरिन्निघ्नन् भुवनमचर जाम्भवान् भक्तिशाली तावद्दैत्यस्त्वन्मतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गदा भङ्गमापन् कालात्मायो वसति पुरतो यद्वशात् प्राग्जितो स्मः किं वो युद्धैरिति बलिगिरा तेत पातालमापुः पाशैर्बद्धं पतकपतिना पाशैर्बद्धं पतकपतिना दैत्यमुच्चैरवाधीः तार्तेयीकं दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवित्वाम् तर्पोचित्यै विकितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भजस पुनरित्यन्व गृह्णा बलिन्तं बिभ्रैः सन्तानितमकवरः पागिवातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम 31तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते, नारायणाखिल गुरो भगवन् नमस्ते। अथ 22तमं दशकं मत्स्यावतारवर्णनं
पुरा हयग्रीव महासुरेण षष्ठान्तरान्तोत्यत काण्टकल्पे निद्रोन्मुख ब्रह्ममुखादृतेषु देवेष्वदित्सः किल मत्स्यरूपं सत्यो वृतस्य द्रिमिलादिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ स्वञ्जलिता कृतिस्त्वं कराञ्जलौ स्वञ्जलिताकृतिस्त्वम् अदृश्यताः कश्चन बालमीनः क्षिप्तञ्जले त्वाञ्चकितौ विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोऽपि स्कलशीञ्च कूपम् वापिं सरश्चानशिषे विभो त्वम् लोकप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पति दृक्षुमेनं सत्तागमास्वीति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सद्दर्शिभिः सार्धमपारवारिन् युद्घूर्णमान शरणय्ययौ त्वां धरान् त्वदा देशकरीमवाप्ता नौरूपिणी मारुरुभुस्तदा ते तत्कम्पकं प्रेषुत तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् जशाकृतिं योजनलक्षदीर्घां दधानमुच्चैतर तेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वदुङ्गशृङ्गे तरणीं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो निवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यवृतभूमितन्तं वैवस्यताख्यं मनुमाददानः क्रोधाद्धयग्रीवमभिधृतो भूः शतवक्षसन्तं निपात्य दैत्यन् निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रपञ्चनाकार पते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम 32तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते।